हेरम्बासुरपूजितो गुणमयो लम्बोदराश्रीयुतो श्रीशुण्डो गजकर्णको गजमुखो गम्भीरविद्यो गुणी गौर्यापुत्र गणेश्वरो हरसुतो गोविन्दपूजाकृतो यात्रा जन्म विवाह यज्ञसमये ऊर्जात् सदा मङ्गलम्। ॐ मा आनो भद्राः क्रतवो जन्तु विश्वतोदधासो अपरीतास उद्विदः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्ऋजूयतां देवानागुं रातिरभिनो निवर्ततां मा देवानागुं सख्यमुपसे दिवा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुं महे वयं भगं मित्रमदितिं दक्षमस्ति धम्मा अर्जमानं वरुणगुं सोममश्विना सरस्वती नः शुभगामयस्कर्त तन्नो पातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिताद्यौः तद्गावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्या जुवं मातमीशानं जगतसुखपतिं धियं जिन्वमवसे हुम्महे वयं मा पूखानोज्जथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वामरुतः वृष्णिमातरः शुभं जावान्नो विदधे भुजगमयः अग्निजिह्वा मनवः सूरचक्षुषो विश्वेनो देवा अवशागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्थिरो भृवसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जत्रा नशक्राजरसं धनुन्नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिखदायुर्गन्तोः अदितिर्द्योरदितिरन्तरिक्षपदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं मा द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर् ब्रह्मशान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु तन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतु। श्रीमन्महागणाधिपते नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। सचीपुरन्द्राभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपते नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलायतनो हरिः। तदेव लग्नं सुदिनं तदेव ताराबलं चान्द्रबलं तदेव। विद्याबलं देवबलं तदेव। लक्ष्मीपते तेन्द्रुगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः। येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः। तत्र श्रीर्विजयो विभूतिर्ध्रुवा नीतिर्मतिर्मम। अनन्याश्चिन्त्यन्तो माये जनाः पर्युपासते। तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृतेः सकलकल्याणं भाजनं यत्र जायते। पुरुषं तमजं नित्यं व्रजामि शरणं हरिम्। सर्वेषु आरम्भकार्येषु त्रयस्त्रिभुवनेश्वराः। देवादिशन्तु नः सिद्धिं ब्रह्मेशान जनार्दनः। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं। वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकाम्। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा। निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वकार्येषु सर्वदा। मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वजः। मङ्गलं पुण्डरीकाक्षः मङ्गलायस्तनो हरिः। खर्वं स्थूलतरं गजेन्द्रवदनं लम्बोदरं सुन्दरं। विघ्नेशं मधुगन्धलब्धमधुप व्यालोलगण्डस्थलं। दन्ताघातविदारिताहितजनं सिन्दूरशोभाकरं। वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदां कामदाम्। माटी मिथिला के YouTube channel पर आप सभी का स्वागत है। इस पेज को लाइक, सब्सक्राइब और कमेंट ज़रूर करें। धन्यवाद।